नमस्ते। प्रतिदिनं श्रूयतां मूलं कार्यक्रमे सर्वेषां स्वागतम्। प्रथमः ध्येयमन्त्रं पठामि। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्। आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष ननु कुर्याम विश्वं शांति समन्वितम्। प्रतिदिनं नववादनतः सार्धनववादनपर्यन्तं प्री कॉन्फरेंस कॉल माध्यमेन वर्गं भवति। अष्ट श्लोकान् शृणुमः। ध्वनिमुद्रिणं त्रिवारं शृणुमः म्यूट् मध्ये स्थित्वा अनुवादमः च। प्रतिश्लोके पदानि कानि सन्ति इति पश्यामः। मङ्गलाचरणं श्लोकं पठामि। यस्य ज्ञानदया सिन्धोः अगाधस्यानगा गुणाः, सेव्यतामक्षयो धीराः सश्रियै चामृताय च। इदानीं श्लोकं प्रति गच्छामः। प्रथमं श्लोकम् अस्ति। इदानीं श्लोकं शृणुमः, अनुवादमः च। चूर्णानि वासयोगास्युः भावितं वासितं त्रिषु, संस्कारो गन्धमाल्याद्यैः यस्यात् तदधिवासनम्। श्लोकस्थानी पदानि पश्यामः। प्रथमं पदं चूर्णम्। अकारान्तः नपुंसकलिङ्ग चूर्ण मूलशब्दः। तस्य अर्थः अस्ति पटवासादिक्षोदचूर्णाः। वासयोगः पदम् अकारान्तपुल्लिङ्ग वासयोग मूलशब्दः। तस्य अर्थः अपि पटवासादिक्षोदचूर्णाः। द्वौ पदं समानार्थम्। तदनन्तरं भावितः पदम् अकारान्त त्रीलिङ्गविशेषण भावितमूलशब्दः। तस्य अर्थः अस्ति द्रव्यभावितवस्तु। वासितः पदम् तम् अपि अकारान्त त्रिलिङ्गविशेषण वासित मूलशब्दः समानर्थ। अधिवासनम् अकारान्त नपुंसकलिङ्ग अधिवासन मूलशब्दः। अर्थः अस्ति गन्धपुष्पोपचारः। गन्धपुष्पोपचारः द्विवारं श्लोकं शृणुमः। चूर्णानि वासयोगास्युः भावितं वासितं त्रिषु, संस्कारो गन्धमाल्याद्यैः यस्यात् तदधिवासनम्।
पुनः एक बार चूर्णानिवासयोगास्युः भावितं वासितं त्रिशो संस्कारो गन्धमाल्याद्यैः यस्यात् तदधिवासनम्। अग्रे गच्छामः। माल्यं मालास्रजो मूर्ध्नि केशमध्येतुगर्भकः प्रभ्रष्टकं शिखालम्बी पुरोऽन्यस्तं ललामकम्। श्लोकस्थानि पदानि पश्यामः। प्रथमं पदम् अस्ति माल्यम्, अकारान्त पुल्लिङ्ग अकारान्त नपुंसकलिङ्ग, माल्य मूलशब्दः। कस्य अर्थ अस्ति मूर्ध्नि धृत कुसुमावलीः। तदनन्तरं पदं माला, अकारान्त स्त्रीलिङ्ग माला मूलशब्दः, समानर्थ मूर्ध्नि धृत कुसुमावलीः। श्रक् पदम् चकारान्त स्त्रीलिङ्ग स्रज मूलशब्दः, समानर्थ मूर्ध्नि धृत कुसुमावलीः। त्रयम् अपि समानर्थ पदानि सन्ति। गर्भकः अकारान्त पुल्लिङ्ग गर्भक मूलशब्दः, अर्थ अस्ति केश मध्यग गर्भ माला, केश मध्य गर्भ माला। तदनन्तरं पदमस्ति प्रभ्रष्टकम्, अकारान्त नपुंसकलिङ्ग प्रभ्रष्टक मूलशब्दः, तस्य अर्थ अस्ति शिखायां लम्बमान पुष्पमाला। अन्तिमपदमस्ति ललामकम्, अकारान्त नपुंसकलिङ्ग ललामक मूलशब्दः, तस्य अर्थ अस्ति ललाटधृत पुष्पमाला। श्लोकम् पुनः शृणुमः द्विवारम्। माल्यं मालास्रजो मूर्ध्नि केशमध्येतुगर्भकः प्रभ्रष्टकं शिखालम्बी पुरोऽन्यस्तं ललामकम्। पुनः एकवार। माल्यं मालास्रजो मूर्ध्नि केशमध्येतुगर्भकः प्रभ्रष्टकं शिखालम्बी पुरोऽन्यस्तं ललामकम्। इदानीम् अग्रे गच्छामः। प्रालम्बमृजुलम्बि स्यात् कण्ठाद्वैकक्षिकं तु तत् यत्तर्यक्षिप्तमुदसि शिखास्त्वापीडशेखरौ। अत्र श्लोकस्थानि कानि पदानि इति पश्यामः। प्रथमपदम् अस्ति प्रालम्बम्, अकारान्त नपुंसकलिङ्ग प्रालम्ब मूलशब्दः, अर्थ अस्ति कण्ठे ऋजु लम्बमान पुष्पमाला, कण्ठे ऋजु लम्बमान पुष्पमाला। तदनन्तरं पदम् अस्ति वैकभिक्षकम्, वैकक्षिकम्, वैकक्षिकम्, अकारान्त नपुंसकलिङ्ग वैकक्षिक मूलशब्दः, तस्य अर्थ अस्ति यज्ञोपवित वर्त
भक्ति यज्ञ द्रुत पुष्पमाला। तदनंतरम पदमस्ति आपीडः, अकारांत पुल्लिंग आपीड मूल शब्दः, तस्य अर्थ अस्ति शिखास्थमाल्यम्। अंतिम पदम अस्ति शेखरः, अकारांत पुल्लिंग शेखर मूल शब्दः, समानर्थ शिखास्थमाल्यम्, शिखास्थमाल्यम्। द्विवारं श्लोकं शृणुमः। प्रालम्बमृजुलं विस्यात् कण्ठाद्वैकक्षिकं तु तत् यत्तर्यक्षिप्तमुरसि शिखास्त्वापीडशेखरौ। पुनः एकवार सर्वे अनुवदामः च। प्रालम्बमृजुलं विस्यात् कण्ठाद्वैकक्षिकं तु तत् यत्तर्यक्षिप्तमुरसि शिखास्त्वापीडशेखरौ। रचनास्यात् परिस्यन्दः आभोगः परिपूर्णता उपधानन्तूपबर्हः शय्यायां शयनीयवत्। शोकस्थानि पदानि पश्यामः। प्रथमपदम् अस्ति रचना, अकारान्त स्त्रीलिङ्ग रचना मूलशब्दः, तस्य अर्थः अस्ति माल्यादिरचना। तदनन्तरं परिस्पन्दः पदम्, अकारान्त पुल्लिङ्ग परिस्पन्द मूलशब्दः, समानर्थ माल्यादिरचना। तदनन्तरम् आभोगः पदम्, अकारान्त पुल्लिंग आभोग मूलशब्दः, तस्य अर्थः अस्ति सर्वोपचार परिपूर्णता। तदनन्तरम् पदम् परिपूर्णता, अकारान्त श्रीलिंग परिपूर्णता मूलशब्दः, समानर्थ अस्ति सर्वोपचार परिपूर्णता। अनन्तरम् उपधानम् पदम्, अकारान्त नपुंसकलिङ्ग उपधान मूलशब्दः, कस्य अर्थः अस्ति शिरोनिधानम्, शिरोनिधानम्। तदनन्तरं पदम् उपबर्हः, अकारान्त पुल्लिङ्ग उपबर्ह मूलशब्दः, समानर्थ शिरोनिधानम्। शय्या पदम्, अकारान्त श्रीलिङ्गि शय्या मूलशब्दः, अर्थः अपि शय्या। अन्तिमपदमस्ति शयनीयम्, अकारान्त नपुंसकलिङ्ग शयनीय मूलशब्दः, समानर्थ शय्या। द्विवारं श्लोकं शृणुमः। रचनास्यात् परिस्यन्दः आभोगः परिपूर्णता उपधानन्तूपबर्हः शय्यायां शयनीयवत्। पुनः एकवार। रचनास्यात् परिस्यन्दः आभोगः परिपूर्णता उपधानन्तूपबर्हः शय्यायां शयनीयवत्।
अग्रे गच्छामः। शयनं मञ्चपर्यङ्कपल्यङ्काः खट्वया समाः जेन्दुकः कन्दुको दीपः प्रदीपः पीठमासनम्। श्लोकस्थानि पदानि पश्यामः। प्रथमपदम् अस्ति शयनम्। अकारान्त नपुंसकलिङ्ग शयन मूलशब्दः, अर्थ अस्ति शय्या। अग्रिमपदम् मञ्चः, अकारान्त पुल्लिङ्ग मञ्च मूलशब्दः, तस्य अर्थ अस्ति पर्यङ्कः। तदनन्तरं पर्यङ्कः पदम् अकारान्त पुल्लिङ्ग पर्यङ्क मूलशब्दः, अर्थ अपि पर्यङ्कः। अपि तु पदमस्ति पल्यङ्कः, अकारान्त पुल्लिङ्ग पल्यङ्क मूलशब्दः, समानर्थ पर्यङ्क पर्यङ्कः। खट्वा पदम् अकारान्त स्त्रीलिङ्ग खट्वा मूलशब्दः, समानर्थ अस्ति पर्यङ्कः। चत्वारि पदम् समानर्थ अस्ति पर्यङ्कः। गेन्दुकः पदम् अकारान्त पुल्लिङ्ग गेन्दुक मूलशब्दः, अर्थ अस्ति कन्दुकः। तदनन्तरं पदम् कन्दुकः अकारान्त पुल्लिङ्ग कन्दुक मूलशब्दः, अर्थ अपि कन्दुकः। अग्रिमपदम् दीपः अकारान्त पुल्लिङ्ग दीप मूलशब्दः, अर्थ अस्ति दीपः। तदनन्तरं प्रदीपः पदम् अकारान्त पुल्लिङ्ग प्रदीप मूलशब्दः, अर्थ समानर्थ अस्ति दीपः। अग्रिमपदम् पीठम् अकारान्त नपुंसकलिङ्ग पीठ मूलशब्दः, तस्य अर्थ अस्ति आसनम्। अन्तिमपदमस्ति आसनम्, अकारान्त नपुंसकलिङ्ग आसन शब्द मूलशब्दः, समानर्थ अस्ति आसनम्। इदानीं वयं द्विवारं श्लोकं शृणुमः। शयनं मञ्चपर्यङ्कपल्यङ्काः खट्वया समाः जेन्दुकः कन्दुको दीपः प्रदीपः पीठमासनम्। पुनः एकवार। शयनं मञ्चपर्यङ्कपल्यङ्काः खट्वया समाः जेन्दुकः कन्दुको दीपः प्रदीपः पीठमासनम्। अग्रे गच्छामः। श्लोकं शृणुमः। समुद्गकः सम्पुटकः प्रतिग्राहः पतद्ग्रहः प्रसाधनी कङ्कटिका तिष्ठातः पटवासकः। श्लोकस्थानि पदानि पश्यामः। प्रथमपदमस्ति समुद्गक। समुद्गकः अकारान्त पुल्लिङ्ग समुद्गक मूलशब्दः, अर्थ अस्ति सम्पूटः। तदनन्तरं सम्पूटकः पदम्
अकारांत पुल्लिंग संपुटक मूल शब्द अर्थ समान अर्थ अस्ति संपुट तदनंतरम प्रतिग्राह पदम अकारांत पुल्लिंग प्रतिग्राह मूल शब्द अर्थस्य अर्थ अस्ति प्रतिग्राह तदनंतरम पदग्रह पदम अकारांत पुल्लिंग पतग्रह मूल शब्द तस्य अर्थी अर्थ अपि समान अर्थ अस्ति प्रतिग्राह तदनंतरम प्रसादनी प्रसादनी पदम ईकारांत श्रीलिंगि प्रसादनी मूल शब्द तस्य अर्थ अस्ति केशमार्जनी तदनंतरम पदम कंकतिका अकारांत श्रीलिंगि कंकतिका मूल शब्द समान अर्थ अस्ति केशमार्जनी तदनंतरम पदम पिष्टातः अकारांत पुल्लिंग पिष्टात मूल शब्द अस्य अर्थ अस्ति पटवासक चूर्णः अंतिम पदमस्ति पटवासकः अकारांत पुल्लिंग पटवासक मूल शब्दः समान अर्थ अस्ति पटवासक चूर्णः इदानीं वयं द्विवारं श्लोकं शृणुमः समुद्गकः संपुटकः प्रतिग्राहः पतद्ग्रहः प्रसाधनी कंकटिका पिष्टातः पटवासकः समुद्गकः संपुटकः प्रतिग्राहः पतद्ग्रहः प्रसाधनी कंकटिका पिष्टातः पटवासकः अग्रे गच्छामः शृणुमः दर्पणे मुकुरादर्शौ यजनं तालवृन्तकम् इति मनुष्यवर्गः श्लोकस्थानि पदानि इदम् इदानीं पश्यामः दर्पणः पदम् अकारांत पुल्लिंग नपुंसकलिंग दर्पण मूल शब्द तस्य अर्थ अपि अस्ति दर्पणः तदनंतरम पदम अस्ति मुकुरः अकारांत पुल्लिंग मुकुर मूल शब्द समान अर्थ अस्ति दर्पणः आदर्शः पदम् अकारांत पुल्लिंग आदर्श मूल शब्दः समान अर्थ अस्ति दर्पणः तदनंतरम पदमस्ति व्यजनम् अकारांत नपुंसकलिंग व्यजन मूल शब्दः तस्य अर्थ अस्ति व्यजनम् अंतिम पदमस्ति तालरुंतकम् अकारांत नपुंसकलिंग तालरुंतक मूल शब्दः समान अर्थ अस्ति व्यजनम् इदानीं द्विवारं श्लोकं दर्पणे मुकुरादर्शौ व्यजनं तालवृन्तकम्
इति मनुष्य वर्गः। पुनः एक बार दर्पणे मुकुरादर्शौ व्यजनं तालवृन्तकम् इति मनुष्य वर्गः। अग्रे गच्छामः। इदानीं मनुष्यवर्गः समाप्तः, ब्रह्मवर्गं गच्छामः। शृणुमः। अथ ब्रह्मवर्गः सन्ततिर्गोत्रजननकुलान्यभिजनान्वयौ वंशोऽन्ववायस्सन्तानः वर्णास्तिर्ब्राह्मणादयः। श्लोकस्थानि पदानि पश्यामः। प्रथमपदमस्ति सन्ततिः, इकारान्तस्त्रीलिङ्गे सन्तति मूलशब्दः, तस्य अर्थः अस्ति वंशः। अग्रिमपदं गोत्रम्, अकारान्त नपुंसकलिङ्ग गोत्र मूलशब्दः, समानार्थः अस्ति वंशः। अनन्तरं जननम् पदम्, अकारान्त नपुंसकलिङ्ग जनन मूलशब्दः, समानार्थः अस्ति वंशः। तदनन्तरं पदं कूलम्, अकारान्त नपुंसकलिङ्ग कूल इति मूलशब्दः, समानार्थः अस्ति वंशः। तदनन्तरं पदम् अभिजनः, अकारान्त नपुंसकलिङ्ग अभिजन मूलशब्दः, समानार्थः अस्ति वंशः। तदनन्तरं पदम् अन्वयः, अकारान्त पुल्लिङ्ग अन्वय मूलशब्दः, समानार्थः वंशः। अपि तु पदं वंशः अकारान्त पुल्लिङ्ग वंश मूलशब्दः, समानार्थः अस्ति वंशः। तदनन्तरं पदम् अन्ववायः, अकारान्त पुल्लिङ्ग अन्ववाय मूलशब्दः, समानार्थः वंशः। तदनन्तरं पदमस्ति सन्तानः, अकारान्त पुल्लिङ्ग सन्तान मूलशब्दः, समानार्थः अस्ति वंशः। अन्तिम पदमस्ति वर्णः, अकारान्त पुल्लिङ्ग वर्ण इति मूलशब्दः, तस्य अर्थः अस्ति ब्राह्मणादि वर्णचतुष्टय वाचकः। द्विवारं श्लोकं शृणुमः। अथ ब्रह्मवर्गः सन्ततिर्गोत्रजननकुलान्यभिजनान्वयौ वंशोऽन्ववायः सन्तानः वर्णास्तिर्ब्राह्मणादयः। पुनः एकवार। अथ ब्रह्मवर्गः सन्ततिर्गोत्रजननकुलान्यभिजनान्वयौ वंशोऽन्ववायः सन्तानः वर्णास्तिर्ब्राह्मणादयः। मङ्गलश्लोकं वदामि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्।
ओम शांति शांति शांति। इदानीं कथामाला कार्यक्रमः भविष्यति। संभाषण संदेशात् बालमोदिनी कथाः बाल संस्कृतेन वदन्ति, कृपया शृण्वन्तु। धन्यवाद महोदय।